सर्वेषां विदुषामत्र स्वागतं व्याहरन् कार्यक्रमम् अग्रे सारञ्चेतो हि कश्चित् विलम्बोऽपि सञ्जातः। इदानीं कार्यक्रमस्य तावत् सुभाषरमणाय अस्माकं मध्ये उपस्थिताः वेदमूर्तयः श्रीमन्तः सिद्धान्तमिश्रवर्याः प्रार्थ्यन्ते। पद्येनानेन ते वैदिकमङ्गलाचरणेन कार्यक्रमस्यास्य तावत् शुभारम्भं कुर्वन्तु। मिश्रं सिद्धान्तवर्यं हि वेदमूर्तिमहं मुदा वैदिकं विदधातुं वै माङ्गल्यं तं निवेदये। आदरणीयाः वेदमूर्तयः सिद्धान्त। नमो नमः। श्री गणेशाय नमः। श्री सरस्वत्यै नमः। श्री वेदपुरुषाय नमः। श्री गुरुचरणकमलेभ्यो नमः। हरिः ॐ। ईशावास्यामि गुं सर्वं यत्किञ्च जागतियां जागाता तेन कियत्तेन भुञ्जीथा मातृभाः कस्यस विद्धानं मा कुर्वन्नेवेह कर्माणि जिजीविषेच्छादग्गुं क्षमाः एवं त्वायिनान्यथेतोऽस्ति न कर्माणि पीयते नरे नमः शम्भवाय च मनोभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च हरिः ॐ। हरि ओम्। धन्यवादाः, बहुशः धन्यवादाः आचार्याः। तत्र विदिच्यरमेव भवतां सर्वेषां यद् छत्तीसगढ़ संस्कृत सेवा शिक्षा सेवा संस्थानम् इति संस्थानं तावत् बहु कालात् संस्कृतस्य प्रचाराय प्रसाराय च कार्यं कुर्वदस्ति। अस्माकं सर्वेषां महत् सौभाग्यं वर्तते यदद्य अस्माकम् इदं संस्थानं संस्कृत महोत्सवस्य तावत् शुभारम्भं कृतवान्। यतो हि संस्थानेन कार्यक्रमस्य तावत् गत बहु कालात् संचालनं संवर्धनं विशिष्य संस्कृतस्य उन्नत्यै संस्कृते संरक्षणाय क्रियते। एवं संस्थानं तावद् परम्परायाः संरक्षणार्थं राज्ये संस्कृत विद्यालयानां गुरुकुलानां च व्यवस्थापनार्थं एवं संस्कृत भाषायां वृत्त्यर्थं च कथम अवसराः कल्पनीयाः इति एतत् सर्वं तावत् हृदयनिधाय अस्य संकल्पना विहिता अत्रत्यैः विद्वद्भिः। तत्र च अस्माकं संस्थानस्यास्य अध्यक्षाः विशिष्य अभिनन्दनीयाः आचार्याः श्रीमन्तः नवीन शर्मा महाशयाः एवञ्च उपाध्यक्षाः श्रीमन्तः सुरेश चंद्र तिवारी महाभागाः, सचिव महोदयाः डॉक्टर मनीष शर्मा महाशयाः अस्मन् मित्राणि एवं संगठन सचिवाः आचार्याः मुकेश चतुर्वेदी महाभागाः तथा च वरिष्ठ सदस्यत्वेन अत्र कार्यं कुर्वाणाः आचार्याः मोहन पाठक महाशयाः तथा अस्माकं शिक्षा समिति निदेशकाः डॉक्टर रूपेन्द्र कुमार तिवारी महाशयाः एते समेपि सर्वे तावत् धन्यवादार्हाः। अस्माभिः ज्ञायते यत् अत्र महेश शर्मा महाभागाः अन्येपि विद्वांसः महनीयाः उपस्थिताः सन्ति, अभिनन्दनीयाः। तेषां च तावत् महत् कीर्तिभूताः ते सन्ति। तेषां च सत्प्रयासेन एतत् सर्वं सम्यक्तया तावत् प्रचलदस्ति। डॉक्टर तोयनिधि वैष्णव गुरुवर्याः एतेपि सन्नद्धाः सन्ति। भवतां सर्वेषामपि अत्र हार्दिकं स्वागतं वन्दनं च करोमि। इदानीं अद्य यः कार्यक्रमोऽयं निर्धारितः वर्तते गत दिवसात् आरभ्य मन्ये श्रावण शुक्ल प्रतिपद तिथितः आरभ्य इदानीं यावत् महान्तम् उत्सवं पश्यामः वयम्। अद्य मुख्य वक्तृत्वेन अस्माकं मध्ये उपस्थिताः महान्तः कवयः
सुविद्वांसः डॉक्टर राहुल पोखरियाल महाशयाः सन्ति। एते अभिनन्दनीयाः संस्कृतप्रवक्तारः आदर्श महाविद्यालये देवघरे वर्तमानाः। अत्यन्तम् अभिनन्दनीयाः अस्माभिः वन्द्याः। एतेषाम् आगमनेन धन्याः वयम् एतान् तावत् श्रोतुम् अवसरः अस्माभिर्लब्धः। एवं च कार्यक्रमस्य सभाध्यक्षाः महान्तः साहित्यविदः विद्वांसः डॉक्टर निरंजन मिश्र वर्याः गुरुकल्पाः तेऽपि सन्नद्धाः उपस्थिताः सन्ति। तेषामपि तावत् अभिनन्दनं प्रणतपुरस्सरं वर्तते। इदानीं विदुषां स्वागतार्थम् अस्माभिः सादरं निवेद्यन्ते अस्य संस्थानस्य सचिवाः अस्मत् सुहृत्तमाः श्रीमन्तः डॉक्टर मनीष शर्मा महाशयाः। ते राष्ट्रीय शैक्षिकानुसंधान प्रशिक्षण परिषदि देहल्यां सम्प्रति सहायक प्राध्यापकत्वेन विराजन्ते। ते मया निवेद्यन्ते विदुषां स्वागतं कर्तुम्। संस्थान सचिवं मान्यं विद्वांसं स्वसुहृत्तमं श्रीमन्मनीष शर्माणं स्वागतार्थं निवेदये। आदरणीयाः मनीष शर्मा महाभागा। हरि ओम। वर्या ध्वनि श्रूयते वा? मन्ये कुत्रचित् व्यस्ताः सन्ति। अस्तु, क्षम्यतां। तावत् अहमेव एतेषां सर्वेषां विदुषामत्र स्वागतं व्याहरामि हृदा। भवताम् आगमनेन निश्चप्रचं वर्तते यत् कार्यक्रमस्य साफल्यं न पूर्वविदितमेव ध्वनि आयाति अस्माभिः। अधुना अधुना ध्वनि आयाति। आगतम् आगतम्। अस्तु अस्तु, स्वागतम्। क्षम्यताम्। इदानीम् आचार्याः सचिव महोदयाः निवेद्यन्ते डॉक्टर मनीष शर्माणः। कृपया विदुषां स्वागतं कुर्वन्तु। धन्यवादाः आचार्याः सञ्चालकेभ्यः। अद्यतनीयस्य अस्माकं कार्यक्रमस्य 15 दिवसात्मक संस्कृत महोत्सवस्य ये अत्र मुख्यवक्तृत्वेन अस्माकं समक्षं विराजमानाः सन्ति डॉक्टर राहुल पोखरियाल महोदयाः। एतेषां संस्थानपक्षतः छत्तीसगढ़ राज्यपक्षतश्च सश्रद्धम् अभिवन्दनम् अत्र स्वागतञ्च कुर्मः। भवन्तः आदर्श महाविद्यालये सम्यक्तया अध्यापयन्ति पाठयन्ति च। अत्र अस्मिन् महोत्सवे भूयो भूयः अभिनन्दनं स्वागतं च भवतां वर्तते। इतोपि अस्माकं प्रार्थनाम् अङ्गीकृत्य अत्र समुपस्थिताः श्रद्धेयाः गुरुचरणाः प्राचार्याः आदर्श संस्कृत महाविद्यालयस्य बिहार प्रदेशस्य ये सन्ति डॉक्टर निरंजन मिश्र महोदयाः, तेषां चरणकमलेषु स्वकीयं नतिततिं विनिवेद्य भवतामपि तथैव राज्यपक्षतश्च संस्थानपक्षतः अथ च आयोजनसमितिपक्षतश्च सश्रद्धम् अभिवन्दनम् अथ च अत्र स्वागतम् आचरामि करोमि। इतोपि अन्येपि अस्माकं संरक्षकाः दुर्गमण्डलान्तर्गतस्य डॉक्टर महेशचंद्र शर्मावर्याः अथ च रायपुर मण्डलान्तर्गतस्य डॉक्टर तोयनिधि वैष्णव महोदयाः, अन्येपि खैरागढ़ मण्डलान्तर्गतस्य संयोजिका डॉक्टर पूर्णिमा केलकर महोदया, इतोपि अन्य संस्कृतानुरागिणः तत्तत् मण्डलान्तर्गतस्य सदस्याः समेपि अथ च ऑनलाइन माध्यमेन ये पश्यन्तः अत्र विराजमानाः तेषां समेषाम् अहं स्वागतं व्याहृत्य अविरमामि। धन्यवादाः। धन्यवादाः आदरणीयाः सचिव महोदयाः। तत्र जानन्त्येव भवन्तः यत् साहित्यशास्त्रस्य काव्यस्य तावत् कियान् महिमा वर्तते अस्माकं संस्कृत जगति। काव्यपाठनं तावत् अतीव महत्तरं ततोपि वर्तते। एवं एतादृशाः विद्वांसः ये तावत् काव्यक्षेत्रे लब्धगतिकाः सन्ति, अतीव लब्धप्रतिष्ठाः सन्ति,
तैः तान् श्रोतुम् अवसरः अस्माभिः लभ्यते इति अस्माकं महत् भागधेयं भवति। एतावद् एव मनसि निधाय इदानीं विलम्बम् अकृत्वैव अहम् आकारयामि पद्येन अनेन। अत्र अद्य ये मुख्यवक्तारः सन्ति अस्माकं विद्वांसः डॉक्टर राहुल पोखरियाल महाशयाः। मुख्यवक्ता सुकाव्यस्य कर्ता बुधैर्, मुख्यवक्ता सुकाव्यस्य कर्ता बुधैर्मानितो काव्यवेत्ता गुणीय सुधी, मानितो काव्यवेत्ता गुणीय सुधी। तं सुवेग्यं मुदा राहुलं वै बुधं, काव्यपाठाय सम्प्रार्थये सादरं, काव्यपाठाय सम्प्रार्थये सादरम्। आदरणीयाः डॉक्टर पोखरियाल महाशयाः, कविवर्याः। धन्यवादाः आचार्यप्रवराः। अहो बकीयं स्तनकालकूटं, जिघांसया पाय यदप्यसाध्वी, लेभे गतिं धात्र्युचितां ततोऽन्यं, कं वा दयालुं शरणं व्रजेमा, कं वा दयालुं शरणं व्रजेमा। सदा शिवसमारम्भां शङ्कराचार्यमध्यमाम्, अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परां, वन्दे गुरुपरम्पराम्। यथा वयं जानीमः, छत्तीसगढ़ राज्ये स्थितं लसितं छत्तीसगढ़ संस्कृत शिक्षा सेवा संस्थानम्, येन संस्थानेन 15 दिवसात्मक संस्कृत महोत्सवः समाचर्यते समायोज्यते च। यस्मिन् महोत्सवे अनेकाः प्रतियोगिताः विविधाः कार्यक्रमाः संरचिताः। संस्कृतस्य प्रचाराय प्रसाराय च संस्थानमिदं महत् उपकारकम्। अस्य संस्थानस्य ये अध्यक्षाः भवन्ति आदरणीयाः संस्कृति संपोषकाः आचार्य नवीन शर्म महोदयाः, तथा च ये अस्य संस्थानस्य उपाध्यक्षाः सुरेश चंद्र तिवारी वर्याः श्रद्धेयाः आचार्याः, तथा च ये सचिव महोदयाः आदरणीयाः डॉक्टर मनीष शर्म महोदयाः, तथा च अन्ये अपि ये पदाधिकारिणः सर्वे अपि अभिनन्दनीयाः अभिवन्दनीयाः सन्ति। ये च अहर्निशं संस्कृतस्य प्रचाराय प्रसाराय च कार्यं कुर्वन्तः सन्ति। अतः तादृशाः आचार्याः सर्वदा मया वन्दनीयाः अभिनन्दनीयाः। अस्य कार्यक्रमस्य ये अध्यक्षपदं निर्वहन्ति तादृशाः मम गुरुवः, येषां कृपा सदैव मयि वर्तते, तादृशाः आदर्शभूताः परमविद्वांसः साहित्यशास्त्रमर्मज्ञाः, येषां लेखनी सततं नवं काव्यं विरचन्ति भवति, लिखन्ति भवति, तादृशाः
आचार्याः अस्माकं गुरुवः डॉक्टर निरंजन मिश्र गुरुवर्याः तेषाम् अपि अहं हार्दिकं स्वागतम् अभिनन्दनं प्रणामाञ्जलिं च वितनोमि। इदानीम् अस्य कार्यक्रमस्य ये संयोजकाः ये च महाकवयः मम अग्रजाः डॉक्टर विवेक पांडे जी महोदयाः श्रद्धेयाः, अतः भवतामपि अहं हार्दिकम् अभिनन्दनं स्वागतं च व्याहरामि। यतोहि काव्यकरणाय अहम् आहूतः, नाहं तथा कविः, परञ्च गुरु कृपा प्रसादात् एव कवित्वेन अत्र उपस्थितोऽस्मि। यतोहि काव्यम् अवश्यमेव काचित् प्रतिभावतः एव भवति। काव्यं नैव सरलं, किञ्च यदि गुरुकृपा यदा भवति, भगवत्याः शारदायाः कृपा यदा भवति, तदेव किञ्चित् लेखितुं प्रयतते। महाकविः कालिदासोऽपि ब्रवीति मन्दः कवियसः प्रार्थी गमिष्याम्युपहास्यताम्। एवम् भवताम् औदार्यमेव नैव महान्तः सन्ति। एतत् सत्यता एव, तथापि भवतामेव एतद् मयि कश्चन विशेषानुग्रहः। अतः इदानीम् अहं किं वचामि, काव्यं कर्तुम् अत्र समागतोऽस्मि मुख्यकवित्ररूपेण, अतः काव्यं करोमि। यतोहि काव्यम् एव ये सहृदयानां हृदयं रञ्जयति, तदेव काव्यं भवति। यतोहि ये अहं चिन्तयामि अत्र मम गुरवः सन्ति, तैः अहं पाठितः, यथा भगवान् दासे ते आसन् गुरवः। अतः तस्मिन् समये अहं तु अल्पज्ञः, तथापि गुरवः उक्तवन्तः कि भवान् किञ्चित् काव्यं करोतु, लिखतु। मया उक्तं कथं लिखामि, यतोहि मयि तादृशं सामर्थ्यं नास्ति। अतः कथं, तर्हि गुरवः प्रेरितवन्तः, भवान् लिखतु, अहं सम्मार्जनं करिष्यामि, सम्मार्जिष्यामि, भवान् यत्किमपि आनयति। अहं नीतवान् तत्र किमपि लिखित्वा। तदा गुरवः सम्यक् रूपेण तत्र प्रतिपादितवन्तः, अत्र अस्य अन्वयः नास्ति। इदानीम् अहं सम्यक् रूपेण चिन्तयामि तं प्रसङ्गमपि इदानीम्। अतः ते गुरवः इदानीं साक्षात् अत्र सन्ति। अहं चिन्तयामि शक्तिः तु सर्वेषु वर्तते एव, सर्वेषु जनेषु वर्तते, किन्तु तस्याः शक्तेः स्फुरणं कदा भवति, यदा गुरोः कृपा भवति, तदेव भवति। गुरु कृपां विना तस्याः शक्तेः स्फुरणं नैव भवति। अतः अहम् इदानीं यत् किमपि लिखामि, तस्य आधारभूताः सम्प्रेरकाः अस्माकं गुरुवः निरञ्जन गुरुवः एव सन्ति। अतः तेषां समक्षं किञ्चित् गातुम् इदानीम् अहं प्रयतिष्ये, किञ्च तादृशं सामर्थ्यं तु नास्ति, तथापि यतोहि अल्पज्ञः गुरुवः जानन्ति मद्विषये। अतः इदानीं यथा संस्थानेन अमुना यद्यत् कार्यं क्रियते, कथं क्रियते, अतः किञ्चित् एकं पद्यं संस्थानविषयकं मया लिखितमस्ति। अतः ये अत्रत्याः आचार्याः, अध्यक्षवर्याः अन्ये अपि सन्ति, ते कथं कार्यं कुर्वन्ति, कथं च अयं संस्कृतमहोत्सवः हर्षोल्लासेन सम्पूर्णे भारते समायोज्यते, अतः किञ्चित् एकं काव्यं गायामि। प्राचीनार्ष परम्परामधिधरम्, धरायामिति। प्राचीनार्ष परम्परामधिधरम्, नव्यादिकार्यक्रमै संस्थे सा सफला प्रसारयति गीतांजलि स्थामुदा। गीतांजलि नगरे स्थिता एषा संस्था। संस्थे सा सफला प्रसारयति गीतांजलि स्थामुदा। विद्वद्वृन्दमुखारविन्दवचनैर्
दिव्योत्सवो राजिता। कैसे ये दिव्य उत्सव इस समय देदीप्यमान हो रहा है? तो विद्वद्वृंद मुखारविंद वचनेर दिव्योत्सवो राजिता। धन्यास्ते भुवि संस्कृतार्पित सुखा आयोजका साधव। धन्यास्ते भुवि संस्कृतार्पित सुखा आयोजिता साधव इति एकं पद्यं संस्थानाय अहम् अर्पयामि। कथम् अनेन संस्थानेन कार्यं क्रियते। इदानीम् एकं काव्यं गायामि, यतोहि स्वतन्त्रता दिवसः अस्माभिः आचरितः। तस्य स्वतन्त्रता दिवसस्य उपलक्ष्ये एव मया एकं काव्यं रचितम्। अतः इदानीम् अवसरः अयं स्वतन्त्रतोत्सवः एव अस्माभिः आचर्यते संस्कृतस्यापि। अतः तस्मिन् कीदृशं भारतं वयं वन्दे अहं किञ्चित् पठामि। भवन्तः श्रोतारः काव्यपिपासवः सम्यक् रूपेण मां शृण्वन्ति, आशीर्वादं च यच्छन्ति इति मम सौभाग्यमेव। दिव्योत्तमोदयमयो ज्वलभव्यभालम्। कीदृशं भारतं? भारतदेशभागं कीदृशं? सर्वाणि पदानि, सर्वाणि वाक्यानि तस्यैव विशेषणानि सन्ति। इदानीं पश्यन्तु। दिव्योत्तमोदयमयो ज्वलभव्यभालम् ज्ञानप्रभेन्दुकिरणाच्छ विशालहारम् देवानुवन्दित सनातन भक्तिजालम् वन्दे कला भवन भारत देश भागम्। वन्दे कला भवन भारत देश भागम्। कीदृशं देशभागं? कला भवन। ये षष्टि ये कला है, ये सन्ति तेषां यद् भवनं वर्तते तादृशं भारतं, भारतदेश भागं वयं वन्दे, भारतं वन्दे, वयं वन्दामहे। अतः द्वितीयं पद्यं। गङ्गातरङ्गधवलोत्तमवन्द्यनीरा गङ्गातरङ्गधवलोत्तमवन्द्यनीरा सिक्तार्धधान्यपरिपूर्णजनाभिमानम् सिक्तार्धधान्यपरिपूर्णजनाभिमानम् नानानवोदितविफुल्लितपुष्पराजम् नानानवोदितविफुल्लितपुष्पराजम् वन्दे कला भवन भारत देश भागम्। वन्दे कला भवन भारत देश भागम्। इदानीं के अस्माकं देशाय स्वकीयं जीवनम् अर्पितवन्तः, तैः पुरुषैः यत् उन्नत राष्ट्रजालं तं शृण्वन्तु। दत्तासु, असुः नाम अत्र प्राणाः। दत्तासु वीर सुखदेव सुभाष चंद्र। दत्तासु वीर सुखदेव सुभाष चंद्र। आजाद राजगुरु लाजपतोत्तमान्या। आजाद राजगुरु लाजपतोत्तमान्या।
टोपे पटेल भगतोन्नत राष्ट्र जालम। टोपे तात्या टोपे इति टोपे स्वीकृतम्। टोपेल पटेल भगतोन्नत राष्ट्र जालम। वंदे कला भवन भारत देश भागम। वंदे कला भवन भारत देश भागम। इदानीं ये क्रान्तिकारिणः केवलं वीराः न भवन्ति, कवयः अपि भवन्ति। अतः कवीनां विषये अपि पश्यन्तु। वाल्मीकि भास भवभूति विशाख दत्ता। वाल्मीकि भास भवभूति विशाख दत्ता। श्रीहर्ष भर्तृहरिमा गसु कालिदासा। श्रीहर्ष भर्तृहरिमा गसु कालिदासा। दंडी सभारवि महा कवि काव्यलापम। दंडी सभारवि महा कवि काव्यलापम। वंदे कला भवन भारत देश भागम। वंदे कला भवन भारत देश भागम। आबाल वृद्ध युव वृंद विहार सारम। आबाल वृद्ध युव वृंद विहार सारम। साधुतमर्षि मुनि वृंद विमुक्ति मार्गम। साधुतमर्षि मुनि वृंद विमुक्ति मार्गम। मद्देश पामर सपत्न कराल कालम। मद्देश पामर सपत्न कराल कालम। वंदे कला भवन भारत देश भागम। वंदे कला भवन भारत देश भागम। शांति प्रिया प्रिय विचार वितान केंद्रम। शांति प्रिय प्रिय विचार वितान केंद्रम। बंधुत्व भाव जननादि पवित्र वेशम। बंधुत्व भाव जननादि पवित्र वेशम। शास्त्रीय गान परिगुंजित कर्ण रागम। शास्त्रीय गान परिगुंजित कर्ण रागम। वंदे कला भवन भारत देश भागम। वंदे कला भवन भारत देश भागम। और किसका ये भारत है? देवाधिदेव शिव पुण्य तपो निधानम। देवाधिदेव शिव पुण्य तपो निधानम। गोपाल के ललितांग कला कलापम। गोपाल के ललितांग कला कलापम। देवी कलेवर शुभांस सुपूज्यमानम। देवियों के सिद्ध पीठों से जो पूज्यमान है। देवी कलेवर शुभांस सुपूज्यमानम। वंदे कला भवन भारत देश भागम। वंदे कला भवन भारत
रतदेशभागम्। अस्य अन्तिमं पद्यमस्ति। हिन्दुषु जैन सिख बौद्धसु मुस्लिमादि, हिन्दुषु जैन सिख बौद्धसु मुस्लिमादि, धर्मा विभासित विचित्र सुरम्य चित्रम्, धर्मा विभासित विचित्र सुरम्य चित्रम्, विस्तीर्ण संस्कृति गुणा कर भव्य कोशम्, विस्तीर्ण संस्कृति गुणा कर भव्य कोशम्, वंदे कला भवन भारत देश भागम्, वंदे कला भवन भारत देश भागम्। एतानि कानिचन पद्यानि मया लिखितानि आसन्। इदानीम् अवसरः प्राप्तः, श्राविताः। इदानीम् एकं गीतं, यतोहि समयः अस्ति वा? आम्, वदतु। एकं गीतं गीत्वा समापयामि। एकं गीतमपि अस्ति, यतोहि रसिकाः तु गीतमेव वाञ्छन्ति प्रायः, अतः गीतमाध्यमेन तान् रसिकान् श्रोतृवृन्दान् वयं आह्लादयामः। अतः तदर्थं कश्चन प्रयासः मया विधीयते। अतः एकं गीतं गायामि। यतोहि इदानीं श्रावणमासः, श्रावणमासे ये पयोधराः भवन्ति ते प्रायः आयान्ति, वर्षन्ति च। तथा च भगवतः कृष्णस्य लीला कथं भवति अस्मिन् मासे अपि पश्यन्तु। मयूरनर्तनमपि कथं भवति, मयूरगुञ्जनं कथं भवति, तथा माधवे धरे अमृतं मुरलीतर्जनमपि कथं भवति, तदपि पश्यन्तु किञ्चित् अनेन गीतमाध्यमेन। समागते पयोधरे मयूरनर्तनम्, समागते पयोधरे मयूरनर्तनम्, मनोविहार कानने सुखानुदर्शनम्, मनोविहार कानने सुखानुदर्शनम्, श्रीललाम लीलया, श्रीललाम लीलया मयूरगुञ्जनम्, माधवाधरे मृतं मुरलीतर्जनम्, माधवाधरे मृतं मुरलीतर्जनम्, समागते पयोधरे मयूरनर्तनम्, मनोविहार कानने सुखानुदर्शनम्, राधया राधितो नन्दनन्दना, राधया राधितो नन्दनन्दना, चराचरार्चितो ललाट पीत चंदना, चराचरार्चितो ललाट पीत चंदना, क्षणे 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 सुगोपिका हृदाकर्षकम्, माधवाधरे मृतं मुरलीतर्जनम्, माधवाधरे मृतं मुरलीतर्जनम्, क्षणे क्षणे सुगोपिका हृदाकर्षकम्, माधवाधरे मृतं मुरलीतर्जनम्। अब जब भगवान अपनी लीला कर रहे हैं तो भगवान शंकर भी नहीं रह पाते। तो देखिए, भगवान भी आ रहे हैं, और भगवान ही नहीं, उनके साथ भगवती भी आएगी। हिमालयान महेश्वरो चिरेण आगता, हिमालयान महेश्वरो चिरेण आगता, केशवास्य दर्शनाय साधु साधका,
केशवास्य दर्शनाय साधु साधका वृन्दावनेऽनुधावति शिवापि सत्वरम् माधवाधरे मृतं मुरलीतर्जनम् माधवाधरे मृतं मुरलीतर्जनम् वृन्दावनेऽनुधावति शिवापि सत्वरम् माधवाधरे मृतं मुरलीतर्जनम् यमुनाकुले सनित्यति मुदा कलेश्वरा यमुनाकुले सनित्यति मुदा कलेश्वरा अरे गोप बंधु जीवनो महाबलो नटेश्वरा गोप बंधु जीवनो महाबलो नटेश्वरा कदम्ब साखी पल्लवेषु रागरञ्जनम् माधवाधरे मृतं मुरलीतर्जनम् कदम्ब साखी पल्लवेषु रागरञ्जनम् माधवाधरे मृतं मुरलीतर्जनम्। और भगवान तो जो कि जगत के धुरंधर है, वो भी यशोदा माता के द्वारा उनको बांध दिया गया और फिर भी वह खुश है। तो उसकी थोड़ा सा एक छटा। यशोदयानुबंधितो जगद्धुरंधरा यशोदयानुबंधितो जगद्धुरंधरा अरे दामनी विपासने हर्षितो विश्वंभरा दामनी विपासने हर्षितो विश्वंभरा मातृमायया प्रभो प्रेम दर्शनम् मातृमायया प्रभो प्रेम दर्शनम् माधवाधरे मृतं मुरलीतर्जनम् माधवाधरे मृतं मुरलीतर्जनम्। अस्य अन्तिमं पद्यम् अस्ति। यतोहि मीरा अपि कथं तं भगवन्तं स्मरति और यद् हलाहलमपि अस्ति तत् सुधामयं कथं भवति तत् पश्यन्तु। तव भक्ति भाव कारणेन मीरया कथं तव भक्ति भाव कारणेन मीरया कथं हलाहलं सुधामयं पीतमद्भुतम् हलाहलं सुधामयं पीतमद्भुतम् मीरया समर्पितं स्वजीवनं द्रुतं मीरया समर्पितं स्वजीवनं द्रुतं माधवाधरे मृतं मुरलीतर्जनम् माधवाधरे मृतं मुरलीतर्जनम् समागते पयोधरे मयूरनर्तनम् मनोविहार कानने सुखानुदर्शनम् मनोविहार कानने सुखानुदर्शनम् श्रीललाम लीलया मयूर गुंजनम् श्रीललाम लीलया मयूर गुंजनम् माधवाधरे मृतं मुरलीतर्जनम् माधवाधरे मृतं मुरलीतर्जनम् माधवाधरे मृतं मुरलीतर्जनम् इति उक्त्वा विरमामि। मम गुरुवः शृण्वन्तः सन्ति। न जाने अहं कथं लिखामि किं गायामि, परन्तु भवतामेव कृपा प्रसादात् किञ्चित् लिखामि। ये गुणाः सन्ति ते तु भवतामेव, ये दोषाः सन्ति ते मम सन्ति ते अहं चिन्तयन् एव लिखामि। गुरुवः भवन्तः स्वकीयम् आशीर्वादं यच्छन्तु। यथा मम लेखनी अपि भवत्सदृशा तु न भवितुं कदापि अर्हति। कदाचित् किञ्चित् प्रतिशतम् एकं द्वयं वा स्यात्।
तथा अहं चिन्तयन् लिखामि और भवताम् आशीर्वादं सदैव स्मरामि, यतोहि अहं जानामि, मया उक्तमपि कि भवन्तः मां प्रेरितवन्तः विद्यालयस्य प्राङ्गणे इदानीं चिन्तयन् अस्मि, यतोहि तदा एव भवन्तः उक्तवन्तः लिखतु भवान्, किञ्चिदपि मां दर्शयतु, अहं सम्मार्जनं करिष्यामि। तस्मिन् दिनात् एव काचित् शक्तिः जागृता मम, और इदानीं किञ्चित् भवतां समक्षमेव गायामि इति तु मां भाग्यमेव अस्ति, सौभाग्यमस्ति अहं चिन्तयन्। अतः सर्वेषां विदुषाम् अहम् इदानीं पुनः पुण्येन प्रणिततिं विनिवेद्य अहं विरमामि। अतः च ये अवसरं प्रकल्पवद्भ्यः सर्वेभ्यः नमांसि भूयांसि। अतः नमो नमः। बहुशो धन्यवादान् व्यनज्मि। तत्र भवद्भ्यः आचार्यवर्याः मुख्य वक्तृत्वेन समुपस्थाय भवन्तः अतीव माधुर्येण रवेण तावत् कवितां प्रस्तुतवन्तः। अहं काव्यं भवदीयं श्रुत्वा इदमेव वच्मि, भवतां काव्यमाधुर्यं श्रुत्वा त्वेवं विधं पुनः, भवतां काव्यमाधुर्यं श्रुत्वा त्वेवं विधं पुनः, मोदमाना वयं सर्वे यच्छामो धन्यतावच, मोदमाना वयं सर्वे यच्छामो धन्यतावच इति विशिष्य धन्यवादाः भवद्भ्यः यत् भवन्तः समुपस्थाय अस्मान् सर्वान् अनुगृहीतवन्तः। एवं सत्यमेव उक्तवन्तो भवन्तः यत् गुरूणां समक्षम् उपस्थाय काव्यं वक्तव्यम् अस्माभिः चेत् तावत् काठिन्यं भवति। एवं भागधेयमपि यत् तादृशाः महान्तः विद्वांसः अस्मद्गुरवः यथा भवन्तः उक्तवन्तः, वयं सर्वेपि तावद् विद्म एव यद् हरिद्वारेपि गुरवः आसन् आदरणीयाः मिश्रगुरवः, तदापि तेषां कीर्तिः समग्रेपि तावत् भारते, इदानीं ते बिहारप्रान्ते समागताः, तेषां तु यत् पदलालित्यं कीदृशं कियद् भवति, कथं करणीयं काव्यम् इति तेषां प्रतिपङ्क्ति दृश्यतां विद्वद्भिः, तदेव परिलक्ष्यते यत् काव्यस्य किं स्वरूपं। तथा भूताः आदर्शभूताः विद्वांसः सन्ति आदरणीयाः मिश्रगुरवः। तर्हि भवतां सर्वेषां भूयो भूयः अभिनन्दनम्। इदानीं संस्थानस्यास्य कृते किञ्चित् तावत् मयापि विहितम् अद्य इदानीमेव, तदहं प्रस्तौमि। अनन्तरं गुरुवर्याणामपि तावद् वक्तव्यं भविष्यति। काव्यं श्रोतुम् अवसरः अस्माभिः लभ्यते अद्य। भवतां चित्रं नैव दृश्यते। चित्रं न दृश्यते, उद्घाटितं तु अस्ति। दृश्यते न वा इदानीं? अधुना दृश्यते। आमां, ध्वनिः श्रूयते न वा? आमां, श्रूयते तत्तु श्रूयते। अस्तु। संस्कृतं संस्कृतिं चोन्नयत् सर्वदा, संस्कृतं संस्कृतिं चोन्नयत् सर्वदा, शास्त्र संरक्षणे तत्परं शोभनं, शास्त्र संरक्षणे तत्परं शोभनं, प्रान्त अस्मिन् सुदिव्ये, प्रान्त अस्मिन् सुदिव्ये सदैवं हिनो, प्रान्त अस्मिन् सुदिव्ये सदैवं हिनो, राजतामेवमेतत् सुसंस्थानकम्, राजतामेवमेतत् सुसंस्थानकम्, ज्ञानदीपं समुज्ज्वालयत् सर्वदा, संस्कृतस्य प्रचारं प्रकुर्वन् मुदा, ज्ञानदीपं समुज्ज्वालयत् सर्वदा। अत्र अस्माकं छत्तीसगढ़ संस्कृत शिक्षा सेवा संस्थानस्य उद्देश्यमपि तावत् किञ्चित् विहितमस्ति। ज्ञानदीपं समुज्ज्वालयत् सर्वदा, संस्कृतस्य प्रचारं प्रकुर्वन् मुदा, शिक्षणं संस्कृतं संस्कृतिं पालयत्, वर्धतामेवमेतत् सुसंस्थानकं, वर्धतामेवमेतत् सुसंस्थानकम्। अन्तिमा पंक्तिः वर्तते, वेद वेदान्त शास्त्राणि संरक्षयत्, भारतीयां सुरीतिं हि संवर्धयत्,
बालवृद्धान् समान शिक्षयत् सर्वदा सेव्यतामेव मे तत्सुसंस्थानकं सेव्यतामेव मे तत् सुसंस्थानकं प्रान्त अस्मिन् सुदिव्ये सदैवं हिनो प्रान्त अस्मिन् सुदिव्ये सदैवं हिनो राजतामेव मे तत्सुसंस्थानकं राजतामेव मे तत्सुसंस्थानकम् इत्येव तावत् उक्त्वा संस्थानस्य कृते यतोहि मन्ये संस्कृतसंस्थानमिदं सेवारूपेण कथं कार्यं तावत् कुर्वदस्ति इति सर्वैः इदानीं ज्ञायते एव। अस्माकं मान्याः अधिकारिणः अत्र तावत् भूयो भूयः परिश्रमम् अपि कुर्वन्ति प्रचारप्रसाराभ्यां, यतोहि सम्यक्तया संस्कृतस्य च संरक्षणं संवर्धनम् एतत् सर्वं स्यात्। अस्तु, इदानीम् अस्माकं तावत् खैरागढ़तः संयोजिका महोदयाः महत्यः कवयित्र्यः सन्ति, डॉक्टर पूर्णिमा महोदयाः, ताः निवेद्यन्ते किञ्चित् वक्तुम् इष्टं ताभिः चेत् कृपया तैरपि उच्यताम्। अद्य ताः अहं पङ्क्त्या अनया अत्र तावत् कार्यक्रमे आकारयामि। विदुष्य तथा प्रीतिभावेन नम्राः सुकाव्य प्रणेत्र्योऽस्मदीयस्य चास्य सुसंस्थानकस्यात्र संयोजिकास्ता निवेद्यन्त एवं विधा पूर्णिमाख्याः। आदरणीयाः डॉक्टर पूर्णिमा केलकर महोदयाः सादरं निवेद्यन्ते। धन्यास्म्यहं। वस्तुतस्तु कवयः क्रान्तदर्शिनः। अद्य मधुरम् एव काव्यं वयं सर्वे शृणुमः। वस्तुतस्तु काव्यस्य तु भावः एव अपारे काव्यसंसारे कविः एकः प्रजापतिः अस्ति। अहं सर्वप्रथमं तु अस्माकं कविवर्य राहुल महोदयं प्रति कथयामि यत् अपारे काव्यसंसारे कविरेकः प्रजापतिः। अपारे काव्यसंसारे कविरेकः प्रजापतिः। नमामि नमामि वाचं नमामि वाचं येषां नमामि वारं वारं कवीश्वरम्। वस्तुतस्तु विवेक महोदयानां कृते अहं कथयामि धन्या सा विवेकबुद्धिः, धन्या सा विवेकबुद्धिः, धन्यं वाचं भवतः, धन्यं वाचं भवतः भवतस्तु सर्वं। धन्यं मधुरं, धन्यं माधुर्यं शब्दस्य, धन्यं काव्यं, धन्यं काव्यं, धन्या कविता। वस्तुतस्तु काव्यम् एव सामान्य रूपेण नपुंसकलिङ्गे आशीर्वाद वाग्भिः वयमपि धन्या धन्यताम् अनुभवामः। तथा च कविता रूपिणी नायिका कविता कामिनेः भवतु भवान् एव विलासः। कालिदासरूपेण यथा विलासः तथा सम्प्रति भवान् एव कविता कामिने विलासः अस्ति। तथा च एका राहुल महोदयस्य कविता कि कलाभवनं भारतम् एव अस्ति। तथा च अहं शास्त्रीय संगीते एका शैली अस्ति ठुमरी। ठुमरी शैल्याम् एव ठुमरी शैलीम् अधिकृत्य महोदयेन एकं तु गीतं
एव गीयते। तथा च अहं तु एकं ठुम्री रूपेण गीतं गायामि, अंशतः एव वर्तते। तथा च नटति राधिका यमुना तीरे, नटति राधिका यमुना तीरे, यमुना तीरे नटति राधिका, यमुना तीरे नटति राधिका, नटति राधिका यमुना तीरे, कुञ्जवने सा हसति राधिका, कुञ्जवने सा हसति राधिका, खेलति राधिका यमुना तीरे, खेलति क्रीडति राधिका यमुना तीरे, नटति राधिका यमुना तीरे, गुञ्जन गुञ्जं गुञ्जं सा गायति, गुञ्जं गुञ्जं गायति सा या, नृत्यति राधिका यमुना तीरे, नटति राधिका यमुना तीरे, नटति राधिका यमुना तीरे। धन्यवादः, नमस्कारः। बहुशः धन्यवादाः। तावत् व्याहरामो वयं भवतीं प्रति, यतोहि आशीर्वाद वाग्भिरपि अनुगृहीताः वयं सर्वे, भवत्यः उपस्थाय अस्मान् सर्वान् अनुगृहीतवत्यः इति कृत्वा विशिष्य धन्यवादाः तावत्। अस्तु, इदानीम् अस्माकं मध्ये अस्मत् गुरवः साहित्याम्बुधिपारङ्गताः सभाध्यक्षरूपेण अत्र विराजमानाः स्वनामधन्याः तत्र भवन्तः डॉक्टर श्री निरंजन मिश्र महोदयाः वर्तमान काले बिहार प्रान्ते आदर्श महाविद्यालये प्राचार्यपदमलं कुर्वाणाः विराजन्ते। ते अद्य अस्माकं भागधेयमेव अस्ति यद् उपस्थिताः पङ्क्त्या अनया अनेन पद्येन आकारयन् अहं तावत् प्रणतिपूर्वकं अत्र प्रस्तौमि। सान्निध्यादिह पुण्यमोत्सवमिमं, सान्निध्यादिह पुण्यमोत्सवमिमं कर्तुं समागत्य ये, इमम् उत्सवं पुण्यं कर्तुं पवित्रं कर्तुं, सान्निध्यादिह पुण्यमोत्सवमिमं कर्तुं समागत्य ये, ह्याध्यक्षं सुविभूषयन्ति विदुषां मान्या इमे सादरम्, वन्द्यन्ते खलु विद्यया विविधया युक्ता चेवाङ्मये श्रीमन्मेषनिरञ्जनाख्य गुरव साहित्य विद्या विदः, श्रीमन्मेषनिरञ्जनाख्य गुरव साहित्य विद्या विदः। सादरं प्रार्थयन्ति साभिनन्दनम् आदरणीयाः सभाध्यक्ष महोदयाः डॉक्टर श्रीमन्तः निरञ्जन मिश्र महाभागा। प्रणामः गुरुः। नमो नमः सर्वेभ्यः। मम ध्वनिः श्रूयते? आमां श्रूयते ध्वनिः गुरुः, श्रूयते। अद्य परिषदः यः कार्यक्रमः ऑनलाइन माध्यमेन आयोजितः वर्तते, वस्तुतः तदर्थम् एते जे आयोजकाः ये च परिषद सदस्याः ते सर्वे वस्तुतः धन्यवादार्हाः सन्ति। यतोहि विकराले कालेऽस्मिन्
काव्यम प्रति श्रद्धया येषाम् उपस्थिते स्यात् तेषाम् अभावः दृश्यते। तत्रापि भवन्तः वा भवतां समेषां प्रयासेन एते जनाः उपस्थिताः सन्ति काव्य विषयक ज्ञानाय, काव्य श्रवणाय, काव्य रसपानाय। ते तु धन्यवादार्हाः सन्त्येव, संयोजकाः विशेष रूपेण धन्यवादार्हाः सन्ति। वस्तुतः अद्य समाजेस्मिन् साहित्यस्यैव आवश्यकता वर्तते। यतो हि साहित्यं भवति व्यावहारिकं ज्ञानम्। व्यवहार विदे इति यद् भवता मम्मटेनोक्तं तद् व्यवहार ज्ञानं परमावश्यकमस्ति इदानीम्। यावत् पर्यन्तं साहित्येन छात्राणां सामाजिकानां संयोजनं न भवति तावत् पर्यन्तं व्यवहार ज्ञानाभावः। व्यवहार ज्ञानाभावात् विशिष्ट पदम आरुह्यापि यंत्रवत् चलित मानवाः भवन्ति न तु वस्तुतः मानवाः। अतः कविता कीदृशी वा कवेः यत् कर्म तत् कियदुपयोगी वर्तते इति स एव जानाति। यत् यः भाव समुद्रेऽस्मिन् तरितुमिच्छति तरन्ति वा। प्रायः कवीनां वाणी सर्वदा तदेव भावम् उद्गिरति पदरूपेण। यस्य भावस्य अनुभूतिः तेन कृता वर्तते समाजे समाजस्य चित्रदर्शनानन्तरम्। हिंदी भाषायां जा उक्ति वर्तते वियोगी होगा पहला कवि, आह से उपजा होगा गान, निकलकर आंखों से चुपचाप वही होगी कविता अनजान। कि जदा कवेः हृदये कापि तादृशी घटना समायाति जा घटना हृदयम् उत्तालयति तरंगवत् करोति तदा तदेव भावः शब्द रूपेण कवेः मुखाद् बहिरायाति। सहृदयाः तत् शब्दं तत् पदं तत् वाक्यं श्रुत्वा तदेव भावं स्वीकरोति यस्य भावस्य कल्पना कवेः हृदये भवति। अतः काव्येन सह समाजस्य संयोजनम् इदानीं परमावश्यकमस्ति यत् भवन्तः कुर्वन्तः सन्ति। अतः भवन्तः सर्वे धन्यवादार्हाः सन्ति। प्रायः कवयः सामाजिक दृश्यं परिलिखन्ति। सामाजिक दृश्यं यदा कविः व्यञ्जनया बोधयति यतो हि अभिधायाः तथा प्रभावो न भवति चेतसि यथा व्यञ्जनायाः प्रभावः भवति। सा घटना सामान्य जनाः स्वयमपि पश्यन्ति परन्तु तद् वक्तुं तस्य हृदये शक्तिर्नास्ति वा वक्तुं नेच्छति। यतो हि इदानीं या परिपाटी प्रचलिता वर्तते यद् जानन्ति सर्वे स्वीकुर्वन्ति सर्वे यदिदम् अनुचितं भवति परंतु वदति कश्चित् नहीं। सर्वे मनसा विचारयन्ति यत् कश्चिदन्यः वदेत्। यदा कश्चिदन्यः वदेत्
तदा अयमपि वदति अहो सत्यम, परंतु स्वयं न वदति। परंतु जे कवयो भवन्ति तेषां हृदये तादृशी स्थितिर् न भवति। यदि कवीनां हृदये तादृशी भावना स्यात् तदा कदापि कवेर् मुखात् निश्चिता कविता कविता न भवितुमर्हति। कविता सर्वदा निर्भया भवति। कविता सर्वदा निरबाधा भवति। कविता सर्वदा उत्सलत् तरंगिणी शुद्धा विशुद्धा परिमार्जिता लोकहितकारिणी जगद्धितैषिणी भवति। सामान्यतया साक्षात् सा कविता जनानां हृदयं विशति सद्भावं जनयति। अतः कवितया नूनमेव योज्याः इदानीं युवानः वृद्धाः सामाजिकाः युवत्यश्च इदानीं राहुलेन यद् गीतं तद् भवद्भिः सर्वैः श्रुतं। वस्तुतः यदा छात्रः अग्रे आयाति तदा गुरूणां हृदये कीदृशी प्रसन्नता जायते इति गुरुरेव जानाति। तदर्थं शब्द प्रयोगो न भवितुमर्हति। अद्य वस्तुतः प्रसन्नोऽस्मि यत् राहुलस्य मुखात् कवितां श्रुत्वा गीतं च निशम्य तद्दिनं स्मरामि यद्दिने काव्यलेखनाय प्रेरितः आसीदयम् हरिद्वारे। तेन प्रयासेन साफल्यम् अधिगतम्। इदानीं बहुषु मंचेषु तत् कविता वस्तुतः श्लाघ्या भवति, जनैः आदृता भवति इति सौभाग्यस्य विषयः। एवमेव अन्येपि भवन्तु। तथाविध प्रार्थनां करोमि सर्वदा भगवन्तं शशिशेखरं यत् समाजे एतादृशाः कवयः सम्भवन्तु समाजं च उत्थान मार्गे नयन्तु। प्रायः श्रुतमासीत् मया एकेन केनचित् द्वित्रिदिवसपूर्वमेव लिखितं फेसबुक पटले यत् संस्कृतस्य ये कवयो भवन्ति ते वर्तमान घटनां न जानन्ति, वर्तमान घटनामादाय कवितां न कुर्वन्ति। मया उक्तं यत् भविता भवता कियत् पठितं, भवता कुत्र कुत्र विलोकितं। यदि भवता न विलोकितं, भवता न पठितं, तेनैव संपूर्ण संस्कृत जगति कथमारोपः विधीयते। अतः आवश्यकता वर्तते पठनस्यापि पाठनस्यापि कवितया सह संयोज्य आत्मानं कविता रसपानस्य आवश्यकता वर्तते। यावत् पर्यन्तं हृदये भावः जागृतः नास्ति तावत् पर्यन्तं कवितायाः महत्त्वं न भवति। अतः सहृदयाः अपि तथा भवन्तु इति मे निवेदनम्। भवतु नाम इदानीं मदीयः कण्ठः अवरुद्धः वर्तते, अतः विशेषं वक्तुं न पारये। इदानीं पद्यद्वयं श्रावयामि। केवलं देशस्य या स्थितिः वर्तते, विशेषतः शिक्षायाः या व्यवस्था वर्तते, तद् वस्तुतः चित्तं रोदयति। तदेव कृत्वा एकं पद्यं शृण्वन्तु तावत्
देशस्यास्य विशिष्टनीतिरचना कारस्य पादाब्जयोः देशस्यास्य विशिष्टनीतिरचनाकारस्य पादाब्जयोः प्रीत्यै वाद्य समर्पयामि ललिता अलङ्कारपुष्पान् सा सौभाग्यततं तनोतु सततं यस्यामलो मोदने सिंहो मूषक सेवको सिंहो मूषक सेवकः करिवरो भीतो सुनावायथा सिंहो मूषक से भीतो सुनावायथा बंधो पश्य बनम सदा श्रमरता संत्यजते जन्तवः ये नित्यं विधिना प्रदत्त विभवैः संतुष्टिं भजन्ते स्वयं स्वाकर्मण्यरतिं कदापि नहि जे कदापि नहीं जे स्कंधे परे सांबलात् क्षिप्त्वा गौरवमाप्तुमेव सहज स्नेहं त्यजन् क्षणे क्षिप्त्वा गौरवमाप्तुमेव सहजं स्नेहं त्यजन् क्षणे मामन्वेषय मां व्रजामि विपुलं त्यक्त्वा त्वदीयाङ्गणम् स्वार्थवशान्नगोत्रज सुखम् आहन्यते केनचित् यत्र स्वार्थवशान्न गोत्रज सुखम् आहन्यते केनचित् दैन्येऽप्यात्मरतिं निपीय सततं दैन्येऽप्यात्मरतिं निपीय सततं जीवन्ति ये जन्तवः तेषां कीर्तिलता प्रसूननिकरो गन्धाहृतं मन्मनः तेषां गंधाहृतं मन्मनः। प्रायः तत्र नेट्वर्क् समस्या अस्ति तथा च स्वास्थ्यमपि तदा अस्मात् वनमेव बलं धन्यवादाः भवन्तः अस्मत्कृते सर्वेभ्यः साधुवादं समर्पयामि। धन्यवाद। बहुशः धन्यवादान् वेनज्मि तत्र भवतः प्रति आदरणीयाः गुरुवर्याः भवन्तः अत्र उपस्थाय अस्मान् सर्वान् अपि धन्यान् कृतवन्तः यतो हि भवादृशानां विदुषाम् उपस्थित्या एव वयं धन्यताम् अनुभवामः। एवं तावत् पद्यद्वयं सामयिकम् अत्र प्रस्तुतम् उपदेशात्मकं यत् उद्बोधनं भवद्भिः विहितं तदस्माकं महते कल्याणाय नूनं भवत्येव। अतः विशिष्य भवतः प्रति सादरं धन्यवादान् व्यनज्मि, प्रणामांश्च समर्पयामि। इदानीम् अत्र अस्माकं संस्थानस्य सचिवाः तत्र सम्मान्याः अस्मन् मित्रमणयः डॉक्टर मनीष शर्मा महाभागाः भाव्यमानानाम् अग्रिम कार्यक्रमाणां संदर्भे किमपि तावत् किञ्चित् सूचयन्ति। अस्तु, डॉक्टर मनीष शर्मा महाभागाः। धन्यवादाः पाण्डे महोदयाः। भवन्तः जानन्त्येव वयम् एकीभूय सोत्साहेन सानन्देन च युगपत् आभासिकपटले
पंचदश दिवसात्मक संस्कृत महोत्सवं मन्यामहे। एतस्मिन्नेव क्रमे श्वः अस्माकं पुरस्तात् केन्द्रीय संस्कृत विश्वविद्यालयस्य साहित्य विभागस्य विभागाध्यक्षाः आचार्याः के विश्वनाथन महोदयाः आगमिष्यन्ति। तत्र संस्कृत साहित्य विषये रूपकाणां मंच प्रस्तुतये च समस्याः समाधानं च इत्यमुं विषयम् अधिकृत्य आचार्याः वक्ष्यन्ति। अवश्यमेव सादरं प्रार्थ्यन्ते भवन्तः अत्र आगत्य तथैव संस्कृत महोत्सवम् अत्र अङ्गीकुर्वन्तु, सोत्साहेन आचरन्तु च इति। धन्यवादाः। अन्येपि अस्माकम् अतिथयः ये अस्माकं प्रार्थनाम् अधिकृत्य अविलम्बेन ते अत्र समाहुताः आगताः, तेषां कृते पौनः पौन्येन धन्यवादं वितनोमि। सर्वेभ्यः धन्यवादाः। अस्तु, बहुशः धन्यवादान् विनज्मि आचार्याः, सचिव महोदयाः। अद्य तावत् कार्यक्रमे अस्मिन् समुपस्थाय महान्तः कवयः विद्वांसः कवितामपि प्रस्तुतवन्तः। आदरणीयाः सभाध्यक्ष महाशयाः आशीर्वचांसि अपि अस्मभ्यं दत्तवन्तः। तदर्थं विदुषां तावद् धन्यवादं विज्ञापयितुम् अहं निवेदयामि। अस्माकं संस्थानस्य शिक्षा समिति निदेशकान् डॉक्टर रूपेन्द्र कुमार तिवारी वर्यान् कृपया तैः विदुषां धन्यवाद ज्ञापनं विधीयताम्। आदरणीयाः डॉक्टर रूपेन्द्र कुमार तिवारी महाशया। नमो वः। नियतीकृतनियमरहितां ह्लादैकमयीमनन्यपरतन्त्रां नवरसरुचिरां निर्मितिं आदधति भारती कवेर्जयति। वयं धन्यधन्याः यतोहि भवद्भिः यद्य समुद्बोधिताः नः। अद्यतन अस्माकं छत्तीसगढ़ संस्कृत शिक्षा सेवा संस्थानस्य आयोज्यमानः 15 दिवसात्मक संस्कृत महोत्सवः वर्तते। तत्र संस्कृत काव्य पाठः। अद्य अस्माकं कवयः मुख्यवक्तारश्च आसन् विद्यावारिधयः श्रीमन्तः धीमन्तः राहुल पोखरियाल महोदयाः। एते संस्कृत प्रवक्तारः सन्ति लक्ष्मी देवी सर्राफ आदर्श महाविद्यालय देवघर तः। एतेषां कृते अहं भूयो भूयः धन्यवादान् वितनोमि। भवन्तः स्वकीय सुमधुर स्वरेण तथा च स्वकीय वाग् वैदग्ध्येन बहु किं वा वदेयं, वयं सर्वे धन्याः जाताः। भवन्तः इतोपि एतादृश यदि अस्माकं कार्यक्रमः भवति चेत् अवश्यमेव आगच्छेयुः इति अस्माकं कामना। इतः परं सभाध्यक्ष पदम् अलङ्कुर्वाणः सन्ति आचार्याः कवयः श्रीमन्तः धीमन्तः विद्यावारिधयः गुरवः निरञ्जन मिश्रवर्याः सन्ति। एते जगदीश नारायण ब्रह्मचर्याश्रमः वर्तते, आदर्श महाविद्यालयः दरभंगा बिहारे। ततः भवन्तः अस्मान् उपकर्तुं समागतवन्तः। अतः भवद्भ्यमपि भूयो भूयः धन्यवादान् वितनोमि, प्रणमामि च। अस्मिन्नेव क्रमे महान् कवित्री तथा च अस्माकं गुरुमातरः सन्ति, याः
भवन्तः जानन्त्येव एताः न केवलं साहित्यशास्त्रे अपि तु नैकेषु शास्त्रेषु निपुणाः सन्ति। यत् किमपि विषयं स्यात् सर्वत्र एतासां गतिः भवति। हिंदी काव्यं वा भवतु, संस्कृत काव्यं वा भवतु, अथ च छत्तीसगढ़ी काव्यं वा भवतु, सर्वत्र एतासां गतिः भवति। अतः एतादृशी अस्माभिः यद् लब्धाः ताभ्यः भूयो भूयः धन्यवादान् वितीर्य मुहुर्मुहुः प्रणमामि, कार्तज्ञं च बिभर्मि। पुनः अग्रे प्रत्येकस्मिन् क्रमे ये आयान्ति तथा च अस्मान् समुद्बोधयन्ति तादृशाः अस्माकं श्रीमन्तः धीमन्तः विद्यावारिधयः महेश्वर्याः सन्ति, तान् अपि भूयो भूयः धन्यवादान् वितनोमि। इतः परम् अस्माकं मित्रमणयः आचार्याः मुकेश्वर्याः सन्ति, एते अस्माकं संगठन मंत्रिणः सन्ति, एतेषां कृते अपि भूयो भूयः धन्यवादान् वितनोमि। पुनः संयोजकस्तत्र दुर्लभः इति उच्यते, तादृशाः अस्माकं मित्रमणयः सन्ति। देहली नगरे निवसति तथापि छत्तीसगढ़े कीदृश संस्कृतस्य विकासः स्यात्, अत्र 15 दिवसात्मक महोत्सवः कथं सारल्येन तथा च उत्कृष्ट माध्यमेन भवतु इति अहर्निशं विचिन्तयन्ति अस्माकं विद्यावारिधयः, वैयाकरणाः, अस्माकं मनीष महोदयः। इतोपि अत्र संचालकाः अस्माकं मित्रमणयः सन्ति, पाण्डेवर्याः। एतेषां कृते अपि एते कवयः अपि सन्ति। एतद् ज्ञात्वा मोमुद्यते मे मनः। अस्मान् अपि तद् यद् धारा अस्ति तत्र योजयन्तु इति प्रार्थयामि। अस्माकमपि मनः भवति एतादृश वयमपि लिखामः इति। श्रुत्वा एव मनः तत्र गच्छति इति। अतः वयं धन्याः एतादृशाः सञ्चालकाः प्राप्ताः, धन्यवादाः। इतोपि अत्र आशुतोष महोदयः दृश्यते, अतः यद् लिखितमस्ति तदेव पठित्वा अहं धन्यवादान् वितनोमि। आशुतोष महोदयः वर्तते आमुखपटले। इतः परम् अन्नपूर्णा इति नाम्नी काचन भगिनी अस्ति, नीतू। इतः परं वैयाकरणाः अस्माकं गुरवः वैष्णवाचार्याः राजन्ते, तेभ्यः अपि धन्यवादाः हार्देन प्रणमामि च। वर्षा तथा च अर्का इति लिखितमस्ति, योग्यता इति अत्र लिखितमस्ति। एतेषां कृते अपि अहं भूयो भूयः धन्यवादान् वितीर्य विरमामि। धन्यवादाः। संचालक महोदयाः संचालयन्तु अग्रे। भवन्तः म्यूट अस्ति पांडे जी, सुंदर बहुशः धन्यवादाः आदरणीयाः भ्रातृवर्याः त्रिपाठी तिवारी महाभागाः। इदानीं कार्यक्रमोऽयम्। आम्, हरिः ओम्। ध्वनिः श्रूयते? आयाति। हरिः ओम्। बहुशः धन्यवादाः तावत् भवद्भ्योऽपि आदरणीयाः तिवारी महाशयाः। तावत् अस्माकं महद्भागधेयम् आसीदद्य यद् विदुषाम् आगमनेन कार्यक्रमोऽयं तावत् अतीव सुन्दररूपेण सम्पन्नतां प्राप्नोति।
एवं अग्रेपि कार्यक्रमाः एवमेव स्युरिति भगवन्तं विश्वनाथं कामयन् अत्र तावत् मन्ये विरामः अस्माभिः कर्तव्यः शान्तिपाठद्वारा। एवं पुनः सर्वेषाम् अत्र स्वागतम् अभिनन्दनम् इति एव सम्प्रार्थयन् अत्र विरमामः। सर्वेपि वदन्ति कल्याणं ॐ सर्वे सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ॐ आदरणीयेभ्यः सर्वेभ्यः तावत् पदाधिकारी